ॐ नमो नारायणाय। ॐ नमो नारायणाय। ॐ एकाग्निकाण्डः प्रारम्भः प्रथमप्रपाठकः। अदितेऽनुमन्यस्व अनुमतेऽनुमन्यस्व सरस्वतेऽनुमन्यस्व देवसवितः प्रसुवा। ॐ अग्नये स्वाहा सोमाय स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा ध्रुवाय भूमाय स्वाहा ध्रुवक्षितये स्वाहा अच्युतक्षितये स्वाहा अग्नये स्विष्टकृते स्वाहा अदितेन्वमग्घस्ताः अनुमतेन्वमग्घस्ताः सरस्वतेन्वमग्घस्ताः देवसवितः प्रासावीः धर्माय स्वाहा अधर्माय स्वाहा अद्भ्यः स्वाहा ओषधिवनस्पतिभ्यः स्वाहा रक्षो देवजनेभ्यः स्वाहा गृह्याभ्यः स्वाहा अवसानेभ्यः स्वाहा अवसानपतिभ्यः स्वाहा सर्वभूतेभ्यः स्वाहा काम स्वाहा अंतरिक्षाय स्वाहा यदेजति जगति यच्च चेष्टति नाम्नो भागे भागो यन्नाम्ने स्वाहा पृथिव्यै स्वाहा सूर्याय स्वाहा चन्द्रमसे स्वाहा नक्षत्रेभ्यः स्वाहा इन्द्राय स्वाहा बृहस्पतये स्वाहा प्रजापतये स्वाहा ब्रह्मणे स्वाहा स्वधा पितृभ्यः स्वाहा नमो रुद्राय पशुपतये स्वाहा ये भूता प्रचरन्ति दिवा नक्तं बलिमिच्छन्तो विदुधस्य प्रेक्ष्याः तेभ्यो बलिं पुष्टिकामो हरामि मयि पुष्टिं पुष्टिपतिर्दधातु स्वाहा। ॐ नमो नारायणाय। ॐ नमो नारायणाय।